बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि धृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः शीक्षाम्याख्यास्यामः वर्णस्वरः मात्राबलं सामसन्धानः इत्युक्तशीक्षाध्यायः सहनौ यशः सहनौ ब्रह्मवक्षसम् अतातत्सगुंहिताय उपनिषतं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिचौषितमधिविद्यमधिप्रजमध्यात्मं कामः सगुंहिता इत्यासक्ष्यते अथाधिलोकं पृथिवीभूररूपं जौरुत्तररूपम् आकाशस्कन्धिः वायुस्सन्धानम् इत्यधिलोकम् अथादिज्यौषिजम् अग्निपूर्वरूपम् आदित्य उत्तररूपम् आपस्कन्धिः वैद्युतसन्धानम् इत्यधिज्यौषिजम् अथादिवीर्यम् आचार्यपूर्वरूपम् अन्तेवासुतररूपं विद्यासन्धिः प्रवचननुसन्धानम् इत्यधिविद्यम् अथादिप्रगजम् मातापूर्वरूपं पितोत्तररूपं प्रजासन्धिः प्रजननुसन्धानम् इत्यधिप्रजम् अदाध्यात्मम् अदराहणुपूर्वरूपम् उत्तराहणुरुत्तररूपम् वांसन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इति महासगुंहिताः एवमेतामः सगुंहिता व्याख्याता वेद संधीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन स्वर्गेण लोकेन यच्छन्दसां वृषभो विश्वरूपः सन्धोभ्यो अद्यात्तं बभूव तमेन्द्रो वेदया शृणोतु अमृतस्य देवकारणो भूयासं शरीरं मे विचक्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विश्रुवं ब्रह्मण कोशोऽसि मेधया विजितः कृतं मे गोपाय आवहन्ति वितन्वाना कुर्वाणाशीरमात्मनः वासागुंसि मम चावश्च अन्नपाने च सर्वदा तदो मे श्रियमावह रोमसां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा यशो जने सानि स्वाहा श्रेयान्वस्य दोषानि स्वाहा संवाभगप्रविशानि स्वाहा समाभगप्रविश स्वाहा तस्मिन् सहस्रसाते निबकावन्त्वयुर्ये स्वाहा यथा प्रवदायन्ति यथा मासा अदर्शरम् एवं मां ब्रह्मचारिणः तादरायन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमावाहि प्रमावद्यस्व भूर्भुवस्सुहरिशिवायेतास्तिस्रो जागृतयः आदामुखैलां चतुर्थीं माघासमस्य प्रवेशयते महयिति सब्रह्म सहात्मा अन्यान्या देवताः भूरिशिवा अयं लोकः सुवलित्यन्तरिक्षं सुवलित्यसौ लोकः महयित्यादित्यः आदित्येन भाव सर्वे
सुवलित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिरुन्ति महीयन्ते भूरिति वा वृषः भुव इति सामानि सुवरिति यजुगुंसि मह इति ब्रह्म ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुव इत्यभाणः सुवरिति ज्ञानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणा महीयन्ते तावा एता सदस्रस्वधुष्टा सदस्रस्वदस्रो व्याहृतयः आयो वेद सवेद ब्रह्म सर्वे स्मै देवा मदिमा वहन्ति स एषोऽन्तर्हृतय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतोधिरन्मयः अन्तरेण तालुके य एतस्तन इवावलम्बते सेन्द्रयोनिः यत्रासौके सान्तो विवर्तते व्यपोक्यशीर्षकभाले भूरित्यग्नौ प्रतिष्ठति भुव इति वायौ सुवलित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति प्रसपतिं वाक्पतिः सचुष्पतिः प्रोक्तपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्मप्राणारामं मनमानन्दं शान्तिसमृतमृतम् इति प्राचीनयोग्योपास्त पृथग्यन्तरिक्षं द्यौर्दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपवोषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अदाध्यात्मं प्राणो ज्ञानो वानः समानः सत्सुश्रो ब्रह्मणो वाक् तत्सर्वभावं सद्दुष्णावास्ति मध्या एतदधिविधाय ऋषिरवोचते पान्तं वा इदं सर्वं पान्तेनैव पान्तद्दुष्कृणोतीति ओमिति ब्रह्म ओमिति इदं सर्वम् ओमित्येतदनुकृति अस्मभा अप्योश्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओं सोमिति सहस्राणि सपुंसन्ति ओमित्यद्वद्युर्प्रतिघटं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रगच्छन्नाथ ब्रह्मोपाप्नवानीति ब्रह्मयोपाप्नोति हृदङ्गस्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च अपत्यस्वाध्याय प्रवचने च समश्च स्वाध्याय प्रवचने च समश्च स्वाध्याय प्रवचने च अग्नयस्य स्वाध्याय प्रवचने च अग्निहोत्रस्य स्वाध्याय प्रवचने च अधिकयस्य स्वाध्याय प्रवचने च मानुषस्य स्वाध्याय प्रवचने च प्रजास्य स्वाध्याय प्रवचने च प्रजनस्य स्वाध्याय प्रवचने च प्रजातिस्य स्वाध्याय प्रवचने च सत्यमिति सत्यवदारातीकः अपैदिकभोनित्यभौरुषिष्टि स्वाध्याय प्रवचने एवेति नभो मौद्गल्यः तद्धितमस्तद्धितमः तान् मृगस्यैव कीर्तिर्वृण्डैरेव ऊर्ध्वविद्रो वाजिनीव समृतमस्मि द्रविणकुन्दलकरं नुवेदामृतोर्षिकः विदिकृतर्गोर्वेदानुमदनं वेदानुसाध्यायों देवासिनमनुसास्ति सत्यं वद धर्मं चर स्वाध्यायान् मा प्रमदः आचार्याय प्रियन्तममादृत्य यदासङ्गतं माव्यहतेतिः सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं भूज्यैन प्रमदितव्यं
स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यं देवविसुराभ्याभ्यान्न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवक्त्राणि कर्माणि तानि सेवितव्यानि नोचितकानि यान्यस्माकं सुचरितानि तानि त्रयोपास्यानि नोचितकानि ये ते शास्त्रशरणो ब्राह्मणाः तेषां प्रयासनेन प्रस्वसितव्यं श्रद्धया देयम् अश्रद्धया देयं श्रिया देयं प्रिया देयं पिया देयं संविदा देयम् अत यदि ते कर्म विचिकित्सा वा वृत्त विचिकित्सा वा स्यात् एतत्र ब्राह्मणाः सम्मर्षिणः कृतायुक्ताः अलुक्षा धर्मकामाः स्युः यदा ते तत्र वर्तेरन् तदा तत्र वर्तेताः अदात्याख्यातेषु एतत्र ब्राह्मणाः संख्या धर्मकामाः स्युः यदा ते तेषु वर्तेरन् तदा तेषु वर्तेताः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवं वैदुपास्यं तन्नो मित्रः वर्णः तन्नो भवद्भ्यः तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुर्विक्रमभगिवादिशं श्रुतमभादिशं सामीति आवीमान् आवीत् वक्तारम् ॐ शान्ति शान्ति शान्तिः